आनो भद्राः क्रतवो जन्तुब्रजवतो दभधासो अपरितास उद्विदाः देवा नो यथा सदमिद्वृद्धे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भदरासुमतिर्जूयतान् देवानाग् रातिरभिनो निवर्ततां देवानाग्मसख्यमुपसे देवान आयुः प्रतिरन्तु जीवसे। न् पूर्वया निविदा होमहे वयं भगं मित्रमदितिं दक्षमश्रिधम्ब अर्जमनं वरुणग्ं सोममश्विना सुभगा मयस्करत् तन्नो वातो मयोभुवा तु भे खजन् तन्माता पृथिवी तत्पीताद्यौ तदग्रावाणाः तत सोमसुतो मयोभुवस्तदश्विना शृणुतन्धिक्ष्ण्या जुवम् तमीशानन् जगतस्तस्तु गदपतिन्धियन् जिन्वमवसे हूमहे वयं पुनो यथा वेदशामसद्वृद्धे रक्षिता पायुरदब्धाः स्वस्थये स्वस्ति न इन्द्रो हृद्धश्रवाः स्वस्ति नाः पूखा विश्ववेदाः स्वस्ति न स्थारकशो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु शुभञ्जावा नो वेदथे कुजगमयाः अग्निजिह्मनवाः शूरचक्षसो विश्वेनुदेवा अवसा गमनिह भदरं कर्णेभिः श्रेणुयामदेवा भद्रं पश्येमाक्षविरजतराः स्थिरैरङ्गैस्तुष्टुवाग्मोशस्तणु बिव्यसेमहि देवहि तञ्जदायुः शतमिन्नु शरदो अन्तिदेवा जतरा नशकरा जरसन्तनूनां पुतरासो जतरपितरो भवन्ति मानुं मध्या रीरिखतायुर्गन्तोः अदितिर्द्यौरदितिरन्तर्क्षमदितिर् माता स पिता स पुत्राः विश्वेदेवा अदितिः पञ्च जना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षान्तिः पृथिवी शान्तिरापाः शान्तिरुखधयाः शान्तिः वनसपतयाः शान्तिर्विषवेदेवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञ शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि जतो यथाः समीहसे ततो नो अभयं कुरु शन्नाः कुरु प्रजाभ्यो भयन्नाः पशुभ्याः सुशान्तिर्भवतु